दशमस्कन्धः अथ त्रिचत्वारिंशोऽध्यायः 43rd chapter from sloka 21. पिबन्त इव चक्षुर्भ्याम् निहृतैव जिह्वया निघ्रन्त इव नासाभ्याम् तुष्यन्त इव बाहुभिः पिबन्त इव चक्षुर्भ्याम् निहृत इव जिह्वया निघ्रन्त इव नासाभ्याम् तुष्यन्त इव बाहुभिः परस्परं ते वै दृष्टं यथा श्रुतम् तद्रूपगुणमाधुर्य स्मारिता इव भगवतः साक्षात् हरे नारायणस्य हि भवतीर्ना विघांशेन वसुदेवस्य वेश्मनि एतो भगवतः साक्षात् हरे नारायणस्य भवतीर्ना विघांशेन वसुदेवस्य वेश्मनि वै किल देवक्या नीतश्च गोकुलम् कालमेतं वसन्मूढः नन्दवेश्मनि कीर्तनानेन नीतान्तम् चक्रवातश्च दानवः गुप्यः केशी नुकोऽन्ये च तद्विधाः चक्रवातश्च दानवः अर्जुनो गुह्यः केशी धेनुकोऽन्ये च तद्विधाः वावस्तपाला एतेन भावाग्नेः परिमोचिताः कालियोद्यमितः सर्प इन्द्रश्च विमदकृतः सप्ताहमेकहस्तेन सप्ताहमेकहस्तेन
प्रवरो मुना वृषवाताशनिभ्यश्च परित्रातं च गोकुलम् सप्ताहमेकहस्तेन वर्षवाताशनिभ्यश्च परित्रातं च गोकुलम् गोप्योऽस्य नित्यमुदित गोप्योऽस्य नित्यमुदिता प्रेक्षणं मुखम् हसितप्रेक्षणं मुखम् पश्यन्त्यो विविधान् तापान् पश्यन्तो विविधान् तापान् मरन्ति स्म आश्रमं मुदा तरन्ति स्म आश्रमं मुदा गोप्योऽस्य नित्यमुदिता हसितप्रेक्षणं मुखम् पश्यन्तो विविधान् तापान् तरन्ति स्म आश्रमं मुदा अनेन वंशोऽयम् वदन्ति अनेन वंशोऽयम् यदोऽसु बहुविश्रुतः यदोऽसु बहुविश्रुतः प्रियं चास्याग्रज श्रीमान् प्रियं यशो महत्त्वं च श्रियं यशो महत्त्वं च लभ्यते परिरक्षितः वदन्ति अनेन वंशोऽयम् यदोऽसु बहुविश्रुतः श्रियं यशो महत्त्वं च लभ्यते परिरक्षितः प्रियं चास्याग्रज श्रीमान् अयं चास्याग्रज श्रीमान् रामः कमललोचनः प्रलम्बो निहतो येन दर्शको ये बकादयः अयं चास्याग्रज श्रीमान् रामः कमललोचनः प्रलम्बो निहतो येन वत्सको ये बकादयः एवं ब्रुवाणेषु जनेष्वेवं ब्रुवाणेषु सूर्येषु निनदत्सु च सूर्येषु निनदत्सु च रामौ समाभाष्य कृष्णरामो समाभाष्य स्वामीरः वाक्यमब्रवीत् जनेष्वेवं ब्रुवाणेषु सूर्येषु निनदत्सु च कृष्णरामो समाभाष्य चाणूरः वाक्यमब्रवीत् हे नन्दसूनो हे राम हे नन्दसूनो हे राम भवन्तौ वीरसम्मतौ भवन्तौ वीरसम्मतौ नियुद्धकुशलौ श्रुत्वा नियुद्धकुशलौ श्रुत्वा यज्ञाहूतो दिदृक्षुणा राज्ञाहूतो हे नन्दसूनो हे राम भवन्तौ वीरसम्मतौ नियुद्धकुशलौ श्रुत्वा राज्ञाहूतो दिदृक्षुणा राज्ञः प्रकुर्वन्त्यः प्रियं राज्ञः प्रकुर्वन्त्यः ते
विन्दन्ति वै प्रजाः श्रेयो विन्दन्ति वै प्रजाः श्रेयो विन्दन्ति वै प्रजाः मनसा कर्मणा वाचा मनसा कर्मणा वाचा मनसा कर्मणा वाचा विपरीतमतोऽन्यथा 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 इयं राज्ञं प्रकुर्वन्त्यः श्रेयो विन्दन्ति प्रजाः मनसा कर्मणा वाचा विपरीतमतोऽन्यथा प्रमुदिता गोपाः नित्यं प्रमुदिता गोपा नित्यं प्रमुदिता गोपा सत्सकाला यथा स्फुटम् वत्सपाला यथा स्फुटम् वत्सपाला यथा स्फुटम् तमेषु मल्लयुद्धेन वनेषु मल्लयुद्धेन वनेषु मल्लयुद्धेन दन्तः चारयन्ति गाः क्रीडन्तः चारयन्ति गाः क्रीडन्तः चारयन्ति गाः नित्यं प्रमुदिता गोपा वत्सपाला यथा स्फुटम् वनेषु मल्लयुद्धेन क्रीडन्तः चारयन्ति गाः राज्ञः प्रियं यूयम् तस्माद्राज्ञः प्रियं यूयम् तस्माद्राज्ञः प्रियं यूयम् वयं च करवामहे वयं च करवामहे वयं च करवामहे भूतानि नः प्रसीदन्ति भूतानि नः प्रसीदन्ति भूतानि नः प्रसीदन्ति सर्वभूतमयो नृपः सर्वभूतमयो नृपः सर्वभूतमयो नृपः तस्माद्राज्ञः प्रियं यूयम् वयं च करवामहे भूतानि नः प्रसीदन्ति सर्वभूतमयो नृपः संज्ञाब्रवीत् कृष्णः तन्निशम्याब्रवीत् कृष्णः तन्निशम्याब्रवीत् कृष्णः काल उचितं वचः देशकाल उचितं वचः देशकाल उचितं वचः नियुद्धमात्मनोभीष्टम् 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 मन्यमानोऽभिनन्द्य च मन्यमानोऽभिनन्द्य च मन्यमानोऽभिनन्द्य च तन्निशम्याब्रवीत् कृष्णः देशकालोचितं वचः नियुद्धमात्मनोभीष्टम् मन्यमानोऽभिनन्द्य च भोजपतेरस्य प्रजाभोजपतेरस्य प्रजाभोजपतेरस्य चापि वनेचराः वयं चापि वनेचराः वयं चापि वनेचराः करवाम प्रियं नित्यम् करवाम प्रियं नित्यम् करवाम प्रियं नित्यम् तन्नः परमनुग्रहः परमनुग्रहः तन्नः परमनुग्रहः प्रजाभोजपतेरस्य वयं चापि वनेचराः करवाम प्रियं नित्यम् तन्नः परमनुग्रहः बालं वयं तुल्यबलैः बाला वयं तुल्यबलैः बाला वयं तुल्यबलैः क्रीडिष्यामो यथोचितम् क्रीडिष्यामो यथोचितम् क्रीडिष्यामो यथोचितम् भवेन् युद्धं मा धर्मः भवेन् युद्धं मा धर्मः भवेन् युद्धं मा धर्मः क्रिकेट् मल्लसभासदः स्पृशेन्मल्लसभासदः स्पृशेन्मल्लसभासदः बाला वयं तुल्यबलैः क्रीडिष्यामो यथोचितम् भवेन् युद्धं मा धर्मः स्पृशेन्मल्लसभासदः चाणूर उवाच चाणूर उवाच चाणूर उवाच निबालो न किशोरस्त्वम् बालो न किशोरस्त्वम् न बालो न किशोरस्त्वम् बलिनां
वरः बलश्च बलिनाम्बरः बलश्च बलिनाम्बरः इभो हतो येन लीलये भो हतो येन लीलये भो हतो येन लीलया इभो हतो येन लीलया इभो हतो येन लीलया इभो हतो येन सहस्रद्वीपसत्त्वभृत् सहस्रद्वीपसत्त्वभृत सहस्रद्वीपसत्त्वभृत चाणूरमुवाच नभालो न किशोरस्त्वं बलश्च बलिनाम्बरः लीलया इभो हतो येन सहस्रद्वीपसत्त्वभृत भवद्भ्यां बलिभिः तस्माद्भवद्भ्यां बलिभिः तस्माद्भवद्भ्यां बलिभिः योद्धव्यं न अनयोत्र वै योद्धव्यं न अनयोत्र वै योद्धव्यं न अनयोत्र वै मयि विक्रमवार्ष्णेय मयि विक्रमवार्ष्णेय मयि विक्रमवार्ष्णेय बलेन सह मुक्तिकः बलेन सह मुष्टिकः बलेन सह मुष्टिकः तस्माद्भवद्भ्यां बलिभिः योद्धव्यं न अनयोत्र वै मयि विक्रमवार्ष्णेय बलेन सह मुष्टिकः श्रीमद्भागवते महापुराणे श्रीमद्भागवते महापुराणे श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कुवलया पीडवधो नाम द्विचत्वारिंशोऽध्यायः पूर्वार्धे कुवलया पीडवधो नाम चत्वारिंशोऽध्यायः पूर्वार्धे कुवलया पीडवधो नाम चत्वारिंशोऽध्यायः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कुवलया पीडवधो नाम चत्वारिंशोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणम्